गुरु गुरु ब्रह्मा गुरु विष्णु गुरु साक्षात् परम ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सदाशिव समारंभां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरु परम्परां। परम सम्माननीयः व्यासश्री परिवारस्य महामान्याः सदस्याः, भगवत्याः शारदाम्बिकायाः सुभाशिषा विदुषां च परम प्रीत्या इयं ज्ञानगंगाधारा अद्यावधि अव्याहता सति प्रसरति। तत्र प्रायशः 74तमं व्याख्यानम् अस्माभिः समाप्तम्। अद्य 75तमं व्याख्यानं भविष्यति। आदौ 50 व्याख्यानानि अस्माभिः प्रायोजितानि प्राचीनकाव्यानि उररीकृत्य, ततः प्रभृति 51तः इदानीं यावत् आधुनिककाव्यानाम् उपरि गवेषणाधारा या अस्ति तां धाराम् उररीकृत्य विचारः प्रचलति। अस्मिन् क्रमे अद्य अस्माभिः सह संयुक्ताः सन्ति अस्माकम् उत्कलस्य वरपुत्राः, भारतस्य लब्धप्रतिष्ठाः विद्वांसः। अर्वाचीनकाव्ये शब्दशास्त्रे च कृतभूरि परिश्रमः तलस्पर्शि विद्वांसः अस्माकं कनिष्ठ भ्रातृतुल्याः संस्कृतजगतः प्रथितयशस्काः डॉक्टर गिरिधारी पंडा महोदयः। आचार्याणां गिरिधारी पंडा महोदयानां प्रयासेन मेदिनीपुर स्वयं शासित महाविद्यालये संस्कृतस्य एकं वातावरणं सदा सर्वदा प्रचलति। अन्यत्र विभागे यथा कार्यक्रमाः प्रचलन्ति तथा अत्र अधिकतया एव कार्यक्रमाः प्रचलन्ति, येन गिरिधारी पंडा महोदयानां प्रयासः तत्र संस्कृतप्रयासः एव प्रतिभाति। सर्वे च आनन्दिताः। यद्यपि अस्माकं आधारपुरुषाः येषामुपरि सम्पूर्ण अर्वाचीन विषयस्य दायित्वं न्यस्तमस्ति। अर्थात् व्यङ्ग्य शब्दस्य प्रयोगः अस्माभिः काव्ये तो वाक्यार्थात् व्यङ्ग्यार्थस्य चमत्कारः वा व्यङ्ग्य यदा व्यञ्जनया एव अवबुध्यते तदा व्यवह्रियते। किन्तु उत्कलीय काचित् परम्परा वर्तते, तत्र व्यङ्ग्यकथा इति कथनेन अन्योक्ति कश्चन यदि किमपि करोति समाजस्य क्षते तत्र आक्षेपं कृत्वा यदा कश्चित् किमपि वदति तदा तु व्यङ्ग्य उच्यते। तथैव उत्कलीय परम्पराम् उररीकृत्य एव अस्माकम् उत्कलीयाः प्रमोदचन्द्र नायक महोदयाः दामोदर संस्कृत महाविद्यालयस्य अध्यक्षः आसन्। किन्तु तेषां कथा अत्यन्त समाजोपकारिण्यः भवन्ति। समाजस्य कृते आचार्याणां महत् अवदानमस्ति। समाजस्य परिवर्तनं कथं स्यात्, कुत्र समाजस्य क्षतिर्भवति, तत्र राजनेतारः किं कुर्वन्ति, साधारणजनाः किं कुर्वन्ति, साधारणजनानां कृते किं करणीयमस्ति, अत्र ये वञ्चकाः सन्ति ते कथं तस्मान् वञ्चयन्ति इत्यादि विषये तेषां बह्व्यः कथाः सन्ति। एव ताः कथाः आधारीकृत्य अद्य व्याख्यानं भविष्यति। साक्षात् मन्ये प्रमोदचन्द्र नायक महोदय अपि अद्य समुपस्थिताः सन्ति। अस्माकं सौभाग्यं येषामुपरि चर्चा भविष्यति तेभ्यः आचार्येभ्यः प्रणतिं समर्पयामः। इदानीम् अहम् अनुरुन्धे दुर्गाशरणरथ महोदयः एव वैदिकमङ्गलवाक्यम् उपस्थापयिष्यति। तदनन्तरं प्रशान्तकुमार महला महोदय, ये तु अस्माकं संयोजकाः सन्ति रायगञ्ज विश्वविद्यालयस्य संस्कृत विभागाध्यक्षाः, ते कार्यक्रमं परिचालयिष्यन्ति। आचार्याणां प्रमोदचन्द्र मिश्र महोदयानाम् एव पद्यमयं स्वागतवाक्यं वयं श्रोष्यामः। आचार्य हरिकृष्ण सत्पथि महोदयानां च उद्बोधनं श्रुत्वा गिरिधारी पंडा महोदयानां मुखारविन्दात् प्रमोद नायक महोदयानां व्यङ्ग्यकथासु गवेषणाधारा इति विषयम् उररीकृत्य व्याख्यानं श्रोष्यामः। अस्तु, इदानीं दुर्गाशरणरथ महोदयाः सम्प्रार्थ्यन्ते। श्रीगुरुभ्यो नमः। हरिः ओम्। ईशवानि देव सवितर्दुरितानि परासुव
यद्भद्रन्तन्न आसुव प्रणो यच्छत्वर्यमा प्रपूषा प्रसरस्वती प्रवाग्देवी ददातु नः अर्यमणं वरु बृहस्पतिमिन्द्रं दानाय चोदया उवाचं विष्णुगो सरस्वती गो सवितारं च वाजिनं हरिः ओम्। ओ नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। वैमान्यः महर्षि राष्ट्रीय व्यासदेव प्राच्य विद्या गवेषणा केन्द्र पक्षतः समायोजितायाः शतकाव्य व्याख्यानमालायाः अपि च अर्वाचीन काव्येषु गवेषणाधारा इति कार्यक्रमस्य सभापतयः अस्माकं समेषां प्रातस्मरणीयः भारतमातुः योग्यतमः दायादाः भारतायनं विश्वायनं प्रभृतीनां महाकाव्यानां रचयितारः बहूनां विश्वविद्यालयानां कुलपतिचराः वाग्मिनः हरिकृष्ण सत्पथी महोदयाः ये भवन्ति अस्य कार्यक्रमस्य सभापतयः तेषां चरणकमलयोः आदौ अहं नतिततिः विनिवेदयामि। पुनश्च भवन्तः जानन्ति अस्माभिः सह ये संयोजिताः सन्ति जे प्रस्तावनाम् अत्र उपस्थापयिष्यन्ति अपि च आनुष्ठानिक रूपेण अत्र उपस्थितेभ्यः सर्वेभ्यः स्वागतं करिष्यन्ति ते अपि अस्माकं समेषां प्रातस्मरणीयाः आचार्याः गुरवः प्रमोदचन्द्र मिश्र महोदयाः। भवन्तः तेषां समीपे ज्ञातवन्तः ते कथं कविता व्याजेन अत्र उपस्थितेभ्यः सर्वेभ्यः मंगलं सर्वेभ्यः स्वागतं कुर्वन्ति। ते न केवलं साहित्यशास्त्रे अपि तु योगशास्त्रे अपि च आयुर्वेद शास्त्रे कृतभरी परिश्रमाः भवन्ति। इति हेतोः तेषां महनीयानाम् आचार्याणाम् अस्य कार्यक्रमस्य प्रारम्भे तेषां चरणकमलयोः नतिततिः विनिवेदयामि अपि च व्यासश्री परिवार पक्षतः तेषां स्वागतं व्याहरामि। पुनश्च यथा भवन्तः श्रुतवन्तः अद्य कार्यक्रमस्य ये भवन्ति आधारपुरुषाः तेषां परिचयस्य आवश्यकता नास्ति यतोहि ते अस्माभिः सह तदेव संयुक्ताः सन्ति। इतः पूर्वं वारद्वयम् अत्र व्यासश्री पटले आगत्य तेषां वैदुष्यं प्रदर्शितवन्तः। ते भवन्ति अस्माकं मम अनुजकल्पाः व्याकरणादि शास्त्रेषु कृतपरिश्रमाः आचार्यः डॉक्टर गिरिधारी पण्डा महोदयः। यथा भवन्तः श्रुतवन्तः मेदिनीपुर स्वयं शासित महाविद्यालये जस्तु इदानीं विश्वविद्यालय अचिरेणैव भविष्यति वयं सर्वे जानीमः। तत्र पश्चिमबंग सर्वकार पक्षतः इयं घोषणा संजाता बहुदिनात् प्राक् इदानीं कार्यं प्रचलति विश्वविद्यालय स्तरे यथा अस्य महाविद्यालयस्य उन्नतिः भविष्यति। ते भवन्ति अद्य अस्माकं आधारपुरुषाः इति हेतोः तेषामपि अत्र व्यासश्री परिवार पक्षतः स्वागतं करोमि साधुवादं च विज्ञापयामि। अपि च भवन्तः जानन्ति अस्माकं समन्वयकाः ये भवन्ति ते भवन्ति छात्रवत्सलाः छात्राणां कृते दत्तप्राणाः। कथं छात्राणाम् उपकारः भविष्यति तदर्थं भारतवर्षस्य कोणानुकोणम् अन्वेषणं कृत्वा के किं कुत्र कुर्वन्ति कस्मिन् विषये कस्य पाण्डित्यं वर्तते एतत् सर्वं विचिन्त्य प्रतिरविवासरं तान् आधारपुरुषान् अत्र आहूय अस्माकं छात्राणाम् उपकारं साधयन्ति। इति हेतुः ते अस्माकं नमस्याः बुद्धेश्वर षडङ्गिनः ये भवन्ति आशु कवयः प्रसिद्धाः आलङ्कारिकाः अपि नैकेषु शास्त्रेषु तेषाम् अबाधाः गतिः विद्यते। इति हेतुः व्यासश्री परिवारस्य पक्षतः तेषामपि अहमत्र स्वागतं करोमि। पुनश्च महदिदं सौभाग्यं यथा भवन्तः श्रुतवन्तः अद्य येषां विषये आलोचनं भविष्यति ते भवन्ति अस्माकं समेषामपि परिचिताः। तत्र प्रमोद नायक कृत
साहित्यस्य प्रासंगिकता विषये व्यङ्ग्य साहित्यं कथं तत्र सकारात्मकं परिवर्तनम् आनयति समाजस्य कृते अपि च शासकानां दृक् उन्मोचनं करोति यथार्थमार्गे तान् परिचालयितुं पथं प्रदर्शयति इयं कविता इति हेतोः भवतां चरणकमलयोः नतिततिः पुनः एकवारं विनिवेदयामि। इदानीं समयः सञ्जातः। अस्माकं ये आधारपुरुषाः अद्य उपस्थिताः सन्ति तेषां विषये भवन्तः श्रुतवन्तः। आत्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। वैमान्याः अत्र समुपस्थिताः व्यासश्री परिवारस्य सभापतयः गुरुचरणाः भारतायनस्य भारतस्वरूपाः विद्वांसः प्रोफेसर हरेकृष्ण शतपथी महोदयाः व्यासश्री परिवारस्य मुख्यत्वेन अनुष्ठान रूपेण च अत्र विराजमानाः साहित्य सुधानिधि वरेण्याः सर्वशास्त्रेषु विचक्षणाः प्रोफेसर बुद्धेश्वर षडंगी महोदयाः अत्र समुपस्थिताः न केवलं भारतवर्षे विश्वस्मिन् विश्वे आशु कवि रूपेण प्रतिष्ठिताः गुरवः प्रोफेसर प्रमोद चंद्र मिश्र महोदयाः अत्र संयोजक रूपेण समुपस्थिताः अग्रजाः प्रोफेसर प्रशांत कुमार महला महोदयाः मंगलाचरणं माध्यमेन कार्यक्रमस्यास्य जे सर्वथा एव मंगलं विदधति ते दुर्गा शरण रथ महोदयाः अग्रज कल्पाः सुशांत कुमार राज महोदयाः अत्र समुपस्थिताः सर्वे विद्वांसः गुरवः छात्राः गवेषकाः सर्वेभ्यो नमः। अद्य जेषां विषये अत्र विषयोपस्थापना विद्यते यद्यपि मम अहं ज्वरेण पीडितः कंठस्य तत्र शुद्धता न विद्यते सधीरं वदिष्यामि अत्र उपस्थापयामि। तत्र येषां विषय उपस्थापना अत्र विद्यते ते अत्र संयोजिताः तेभ्यः गुरुवर्येभ्यः प्रोफेसर प्रमोद कुमार नायक महोदयेभ्यः मम नति प्रणतिः। येषां कृपा सलिल सेचनया मम हृत् कानने चित् प्रसूनं प्रसूतं येषां करुणया एव अहम अधुना यावत् मम स्थितिः विद्यते तेभ्यः गुरुवर्येभ्यः साक्षात् गुरुवर्येभ्यः अभिभावकेभ्यः पितृचरणेभ्यः प्रोफेसर प्रमोद कुमार नायक महोदयेभ्यः पुनः प्रणमाञ्जलिं विनिवेद्य विषयोपरि किञ्चित् एव उपस्थापनं करिष्यामि। कारणं तु अत्र सर्वे विद्वांसः सन्ति सर्वेषां मुखारविन्देभ्यः अपि अस्माभिः श्रुता तेषां कथा साहित्यस्य जे विषयाः सन्ति जानि गूढानि रहस्यानि सन्ति तेषां विषये वयं जानीमः। केवलं मात्रं कोच गुरोः रचना कोच अल्प विषय संपन्ना में मतिः तथापि केवलं अत्र उपस्थापक रूपेण काचित् चर्चाम् अत्र वयं करिष्यामः। वयं जानीमः वैदिक कालादारभ्य सुविशालमिदं संस्कृत साहित्यं न केवलं
तस्मिन्नेव युगे समारब्धापि तस्मिन्नेव युगे अधुनातन युगेपि तस्य सुविशालत्वं संस्कृत साहित्यस्य सुविशालत्वं अधुनापि स्वकीयां तनुं वितनुते। वाल्मीकि भास कालिदास दण्डी इत्यादयः ये खलु प्राचीनाः कवयः सन्ति स्वकीयाभिः अनवद्य कृतिभिः लौकिक संस्कृत साहित्यस्य कलेवरं वृद्धिं च साधितवन्तः। आधुनिक कालेपि बहवः कवयः सन्ति। वयं जानीमः सत्यव्रत शास्त्री, रमाकांत शुक्ला, रामकरण शर्मा, श्रीनिवास रथ, अभिराज राजेंद्र मिश्र, राधा वल्लभ त्रिपाठी, प्रोफेसर हरे कृष्ण शतपथी, वनमाली विश्वाल, अरुण रंजन महोदय एवं प्रकारेण बुद्धेश्वर षडंगी प्रभृतयः जे खलु प्रसिद्धाः कवयः स्वकीयया अपूर्वया रचनया अर्वाचीन संस्कृत साहित्यस्य विवृद्धये निरन्तरं प्रयासं कुर्वन्ति। तेषु उत्कलीयाः गुरुवर्याः डॉक्टर प्रमोद कुमार नायक महोदयाः अन्यतमाः। एषां काव्यानां किंच खलु विशेषत्वं व्यंग्य साहित्यम् अत्र विद्यते, व्यंग्य रचना अत्र विद्यते। अर्वाचीन संस्कृत साहित्य जगति यस्य साहित्यं संस्कृत व्यंग्य साहित्य नाम्ना प्रसिद्धम्। वयं व्यंग्य संस्कृत साहित्ये एते खलु न अपितु उत्कल साहित्येपि प्रजातंत्र धरित्री समाज एवं प्रकारेण जानि खलु उत्कल प्रदेशे समाचार पत्राणि भवन्ति अथवा ऑल इंडिया रेडियो भवतु सर्वत्र एव एषां रचना सर्वत्र एव एषां रचनया तत्र तासु पत्रिकासु एतादृशी व्यंग्य रचना परिस्फुटिता जायते। जत्र व्यंग्य रूपाश्रिताः कविताः, काव्यानि, उपन्यासाः, सामाजिक घटना संबलिताः शताधिकाः कथाश्च वर्तन्ते विराजन्ते। गिर्वाण साहित्य जगति वरेण्याः उत्कल सुधानिधि वर्णाः हास्य रसिक अग्रगण्याः एतेषां नाम तु प्रमोद। हास्य रसेन अस्माकं मनः आह्लादयन्ति एते खलु। उत्कल सुधानिधि वर्णाः हास्य रसिक अग्रगण्याः कथा साहित्य निपुणाः काव्य जगति देदीप्यमानाः उत्कलमणि गोपबंधु आदर्शेन अनुप्राणिताः समाज सेवायां निरताः जगन्नाथ कृपा परिधौ संभूताः रघुनाथ अन्नपूर्णा देव्योः वंश गौरवं संवर्ध्यमानाः पतंजलि भर्तृहर्योः पितृचरणाः। अर्थात् अत्र एतेषां पुत्रद्वयं विद्यते। एकः भवति पतंजलिः, अन्यः भवति भर्तृहरिः। यतोहि एते खलु महान् शब्दशास्त्र विचक्षणाः सन्ति। शब्दशास्त्र विचक्षणाः सहृदय मनसि प्रमोदानन्दं साध्यमानाः व्यंग्य साहित्य माध्यमेन सर्वदा सहृदय मनसि प्रमोदानन्दं साध्यमानाः वन्दनीय प्राणाः आद्य गुरुचरणाः दामोदर संस्कृत महाविद्यालयस्य अधुना अध्यक्षं कुर्वाणाः डॉक्टर प्रमोद कुमार नायक महोदयाः स्वकीयासु रचनासु व्यंग्य रूप कथा माध्यमेन आधुनिक समाजस्य अन्याय दुराचार दुर्नीति रूपाः बहुविधायाः समस्यायाः समुद्धरणं विधाय दुर्नीति मुक्तम् एकम् आदर्श समाजं निर्मातुं सर्वदा एव प्रचेष्टां साधयन्ति। काव्य सरस्वती समाराधान तत्परेण अनेन कविवरेण गर्त सबरी दारिद्र्य शतकम् आधुनिक कविता संग्रह इति काव्यानि सुपायनि कृतानि। स्वार्थ बुद्धि विशिष्टस्य व्यक्ति चरित्रस्य विषकुंभं पयोमुखं निवर्ण्य सामाजिक घटनानां रोचक कथा संग्रह भवति कथा सप्ततिः इति नाम्ना प्रसिद्धः कथा ग्रन्थः विरचितः। अलंकार शास्त्र प्रतिपादितेषु 10 विधेषु
प्रहसनमिति रूपकस्य सार्थक्यं यदुक्तम् इतः पूर्वम् अस्माकं गुरुवर्यैः हरे कृष्ण शतपथि महोदयैः अत्र प्रहसनमिति रूपकस्य सार्थक्यं प्रतिपादयन् हास्य रस माध्यमेन समाजस्य कुसंस्कारं तस्य समाधान उपायान् च प्रदर्श्य उवाच कण्डुकल्याणः इति नाम्ना हास्य कथा संग्रह अपि तेन विनिर्मितः। स्वर्गपुरे इति नामधेयं व्यङ्ग्य उपन्यासं विरच्य संस्कृत उपन्यास जगति एकस्याः भिन्न धारायाः बीजम् उपस्थापितम् अनेन यत्र सर्वत्र कलुषित समाजस्य कालिमाः उपपाद्य सुस्थ स्वच्छ समाज गठनाय चेष्टा विहिता। आधुनिक संस्कृत साहित्ये संक्षेपेण तस्य प्रसिद्धाः कृतयः व्यङ्ग्य कथाः भवन्ति। तत्र चतस्रः कथाः भवन्ति व्यङ्ग्य कथाः यथा उवाच कण्डुकल्याणः कथा सप्ततिः स्वर्गादपि गरीयसी अधरं मधुरं व्यङ्ग्य काव्यानि भवन्ति गर्तः सबरी रात्रिर्गमिष्यन्ति दारिद्र्य शतकम् एवं एतद् विहाय अपि एकः उपन्यासः विद्यते व्यङ्ग्य उपन्यासः स्वर्गपुरे इति। अत्र प्रतिपादयितुम् इच्छामि एतेषां विषयस्य उपरि प्रायतः विभिन्नेषु विश्वविद्यालयेषु तत्र गवेषणा अपि विहिता। अत्र मया श्रुतम् एव अत्र समुपस्थिताः भवन्ति तिरुपति राष्ट्रीय संस्कृत विश्वविद्यालयस्य प्रोफेसर श्री ललिता राणी महोदयाः तासां मार्गदर्शनेन शोधछात्रा गौरी बसाकः साहित्य विभागः राष्ट्रीय संस्कृत विश्वविद्यालयः तिरुपतितः एतेषाम् उपरि गवेषणा सञ्जाता। तत्र विषयः प्रमोद कुमार नायक काव्यकृतिषु सामाजिक मूल्यबोधः। अतः ताभ्यः मम प्रणमाञ्जलिः। पुनः अत्र विराजमानाः विद्यन्ते अग्रजकल्पाः प्रोफेसर पूर्णचन्द्र उपाध्याय महोदयाः राजस्थान प्रदेशतः तेषां निर्देशेन अपि एका गवेषिका तत्र एतस्मिन् प्रमोद कुमार नायक महोदयस्य विषये तत्र तस्याः गवेषणा सञ्जाता। गवेषिका भवति शशि माथुरिया मार्गदर्शक प्रोफेसर डॉक्टर पूर्णचन्द्र उपाध्याय महोदयः कोटा यूनिवर्सिटी राजस्थान। तत्र विषयः विद्यते प्रमोद कुमार नायक काव्यकृतिषु सामाजिक मूल्यबोधः इति नाम्ना वा इति विषये तेन गवेषणा तत्र विहिता। पुनः कलकत्ता यूनिवर्सिटी कोलकाता विश्वविद्यालय मध्ये अपि द्वयम् अधर मधुरस्य समीक्षात्मकम् अध्ययनं सुनन्दा दे अत्र एमफिल डिसर्टेशन रूपेण तेनापि अत्र तत्कार्यं विहितं गवेषणा कार्यं विहितं। पुनः मणिपूर्णा मंडल दारिद्र्य शतकम् इति विषयस्य उपरि तस्याः गवेषणा तत्र विहिता। एवं प्रकारेण मम निकटे एतावती सूचना विद्यते। एतद् विहाय अपि तत्र कुत्रापि प्रोफेसर डॉक्टर प्रमोद कुमार नायक महोदयस्य विषयस्य उपरि रचनायाः उपरि अपि गवेषणा भवति। अहं तत्र परिचय माध्यमेन संक्षेपेण तत्र उपस्थापितं। तेषां कथा वैशिष्ट्य विचार रूपेण अत्र किञ्चित् वक्तुम् इच्छामि। कवेः अस्य रचना विश्वम् अधीत्य समीक्षात्मकेन मार्गेण अत्र बहवः तत्र अनेकाः समीक्षकाः सन्ति, समीक्षिकाश्च सन्ति, अनेके समीक्षकाः अनेकाः समीक्षिकाश्च प्रमोद नायकस्य रचनायाः उपरि तासां च समीक्षणं प्रतिपादितं। कवेः अस्य रचना विश्वम् अधीत्य तद् रचना वैशिष्ट्य विषये बहवः समीक्षकाः विद्वांसश्च स्वकीयान् मतान् परिपोषयन्ति।
अस्य रचनासु हास्य चलेन व्यंग्यात्मक शैल्या वा यत् तथ्यम् उपपादितं यत् तत्त्वं तत्र विहितं विद्यते प्रतिपादितं विद्यते तत्र सर्वत्र सुस्थ समाज गठनाय अभिप्रेरणा विहिता विद्यते। दरिद्राणां दुःखस्य वर्णनम् अत्र विशेष भावेन विद्यते। कवेः हृदयं सर्वदा दरिद्राणां दुःख निमित्तं रोदिति। अहं तत्र व्यक्तिगत भावेन अपि जानामि, अत्रापि प्रतिपादनं कर्तुम् इच्छामि। एते महोदयाः न केवलं लेखनी माध्यमेन दरिद्राणां दुःखं दूरीकर्तुं सर्वदा उद्यताः सन्ति, अपितु यत् मया इतः पूर्वम् उल्लिखितं पण्डितमणि उत्कलमणि गोपबन्धु आदर्शेन अनुप्राणिताः एते कवयः महान् कवयः दरिद्राणां दुःखनिवृत्त्यर्थं मनसि आयाति प्रतिदिनं प्रायतः प्रत्यहम् उत्थाय प्रातः काले कोऽपि न जानिष्यति, कोऽपि तत्र केषां पार्श्वे निकटे स्वपरिचयं न दत्त्वा तत्र दरिद्रान् वा दरिद्राणां कृते रूप्यकाणि प्रदायते आगच्छन्ति प्रातः प्रातः एव। न प्रचारः विद्यते, न कथयितुम् तत्र इच्छति अहम् एतदृशं वा एतावत् दानं करिष्यामि इति। एवं प्रकारेण न केवलम् एतत् तेषां रचना विश्वे एव दरिद्राणां कृते तेषां हृदयं सर्वदा स्पन्दितं विद्यते, अपितु प्रकृत जीवने अपि तेषाम् एतादृशी भावना दरिद्राणां छात्राणां कृते पुस्तक विपणनम् एवं भावेन तत्र अनेकाः कथाः विद्यन्ते। मम जीवने अपि तत्र प्रत्यक्षीभूताः विद्यन्ते, यत् भवतु समीक्षकाः अपि तेषां रचना विश्वम् अधीत्य तत्र तेषां स्वकीयं मतान् अत्र प्रतिपादयन्ति। आधुनिक अभिभूतस्य साम्प्रतिक जगतः शाश्वत दुःखाश्रितस्य क्षणिक जीवनस्य क्षणिक सुखस्य विवरणम् अपि वर्तते, यत् अधीत्य सहृदय पाठकाः अवश्यमेव यथोचितां व्यवस्थां ग्रहीतुं शक्नुवन्ति, अथवा स्वस्य जीवने आगतायाः तद्रूपायाः घटनायाः दूरीकरणे समर्थाः भविष्यन्ति। प्रसंगमिमं विवर्ण्य उक्तं च प्रोफेसर अरुणरञ्जन मिश्र महोदयेन कंटेम्पोरारी संस्कृत राइटिंग्स इन ओडिशा इति अभिधेये पुस्तके। His love for society and attack on the immorality has given him a credential of a poet and story written with a social commitment. Most of his stories relate to the poor section of the society or to those who exploit the vulnerable. Arunaranjan Mishra, Contemporary Sanskrit in Odisha, page number 283 इति पदे। एवं प्रकारेण तत्र यथा गर्तः सर्वरी दारिद्र्य शतकम् इति विरच्य तत्र यथा काव्यकारे रूपेण परिचिताः तथैव स्वर्गपुरे इति उपन्यासं विलिख्य उवाच कण्डुकल्याणः स्वर्गादपि गरीयसी कथा सप्तति इति विरच्य च औपन्यासिक रूपेण कथाकार रूपेण च प्रसिद्धाः सन्ति। अतएव तस्य कथासु व्यंग्य माध्यमेन समाजस्य परिवर्धितस्य अत्याचारस्य आवरण परिहितस्य नेत्री समाजस्य कुसंस्कारस्य च प्रकृतं रहस्यम् उन्मोचितं विद्यते। शोषकस्य शोषण विरुद्धे संग्राम करणाय प्रेरणापि विहिता विद्यते, येन समाजः दुर्नीतिमुक्तः भविष्यति, भ्रष्ट व्यक्त चरित्रस्य पुनर्निर्माणमपि भवितुम् अर्हति। तथा च उक्तं समीक्षकया अर्चना तिवारी महोदयया दृक् इति पत्रिकायां विद्यते। प्रमोद नायक की प्राय सभी कथाएं बहुमुखी शोषण, भ्रष्टाचार और विसंगतियों पर व्यंग्य शैली में अपनी बात कह रही है। पुनः एवं प्रकारेण तत्र नारायणदास महोदयः अपि तस्य समीक्षात्मकेन मार्गेण तस्य रचनासु एतस्यां वा एतस्मिन् विषये तत्र अपि प्रतिपादितम्। एवं प्रकारेण तत्र अनेके समीक्षकाः
तेषां वातासां समीक्षासु अस्मिन् विषये सुमहती चर्चा विहिता। स्वतंत्र भारते जनाः स्वस्य उन्नतिं विधातुं प्रयतन्ते, किन्तु तत् प्रयत्ने समाजस्य कलुषितं चित्रं चित्रितं जायते। उन्नति मार्गस्य सर्वस्य दुर्नीतिः प्रविश्य प्रशासने कालुष्यतां साधयति। वयं जानीमः अधुना प्रशासनं केवलं माने सर्वत्र एव प्रशासनं कालुष्यताभिः परिपूर्णं विद्यते। राजनेतारः भवन्तु अथवा शिक्षकाः भवन्तु, राजकर्मचारिणः भवन्तु, समाजसेविनः भवन्तु, सर्वे एव सामूहिक अभिवृद्धिं परित्यज्य स्वस्वार्थसिद्धये निरन्तरं प्रयासं कुर्वन्ति, येन अन्यायः परिवर्तितः भवति, दुर्नीतिः सर्वत्र परिव्याप्ता भवति। फलस्वरूपं राष्ट्रस्य आदर्श जीवनं विफलं भवति। एतादृशीनां सामाजिक घटनानां विवरणं विधाय सप्तति संख्यकानां टूप जातीयाः कथाः विराजन्ते। कुत्र न कथा सप्तति इति ग्रन्थे। तत्र शीर्षकानां नामानि अपि तद्रूपाणि सृष्टतया प्रतिपादितानि कथाकारेण। समाजस्य व्याधिरूपेण कुसंस्कारस्य विषयम् उपवर्ण्य अस्पृश्य इति कथा विकसिता। तत्र एका कथा विद्यते अस्पृश्य। संक्षेपेण अत्र प्रतिपादयितुम् इच्छामि। तत्र अस्पृश्य इति कथा कुसंस्कारस्य विषयम् उपवर्ण्य विद्यते, यत्र अस्पृश्यता समाजस्य व्याधिः इति सिद्धान्तं प्रचारयितुं संस्थापितायाः अस्पृश्यता निरोध समितेः अस्पृश्य नेतारः अपि तदेपक्षया जात्या हीनस्य अस्पृश्य जनस्य समीपे उपविश्य पंक्ति भोजनं न कुर्वन्ति इति वर्णनं विद्यते। व्यङ्ग्य माध्यमेन प्रतिपादितायाः एतस्याः कथायाः प्रमुखम् उद्देश्यं तु समाजे कुसंस्कारस्य भावना एवं रूपेण परिवर्धमाना विद्यते। एतद् विरुद्धे भाष्यमाणाः जनाः अपि कुसंस्कारेण उपनिबद्धाः भवन्ति। एवं रूपेण तत्र भ्रातृप्रेम, नेता, चौरः, निरपेक्षः, रूपाजिना, परिवर्तनं, राजपुत्रः, सेवा, क्रीडा प्रेम, कविः एवं भावेन तत्र सप्तति कथा विद्यन्ते, यत्र सर्वत्र समाजस्य कलुषता उपवर्णिता। लुण्ठितानां लुण्ठन चित्रं चित्रितं विद्यते। दुराचारः समुपस्थापितः। अत्र भिन्नतया प्रतिपादिताः सर्वाः कथाः भिन्नं घटनाम् अवलम्ब्य रचिताः, क्षुद्राकारेण समुपवर्णिताश्च। मानव चरित्रस्य नवनिर्माणाय कथाकारेण स्वकीयः महान् प्रयासः साधितः। प्रसङ्गेऽस्मिन् उक्तं च अन्यतम प्रमुख कथाकारेण डॉक्टर नारायण दास महोदयेन तत्र दृक् इति पत्रिकायां विद्यते 20 भागे। तत्र सरलेषु लघुवाक्येषु जीवनस्य कट्वानुभवानां वर्णनानां चिकित्सक प्रकाशक नेतृ शिक्षकेषु परिव्याप्तानाम् अमानवीय तत्त्वानां निर्वचनं, भ्रष्ट समाजे नष्ट परिवाराणां नवनिर्माणं कथाकारस्य अस्य लक्ष्यं वर्तते। नारायण दास महोदयेन उक्तम्। जम बहुपतिका संवादः, साक्षात्कारः, स्वर्गादपि गरीयसी, आमन्त्रणं, निमित्तमात्रं, परीक्षा आदि भाषा प्रसंगे, सेवक इत्यादयः कथायाः स्वर्गादपि गरीयसी इति व्यङ्ग्य कथा संग्रहे विकसिताः सन्ति, यत्र हास्य व्यङ्ग्य शैल्या सामाजिक समस्या उपवर्णिता विद्यते। अविवक्षित परंपरायाः पुनरुद्धाराय चेष्टा विहिता। तत्र आदर्श जीवन निर्माणाय शिक्षा विहिता वर्तते। अस्मिन् ग्रंथ प्रसंगे उक्तं च अर्वाचीन संस्कृत जगतः अन्यतम प्रसिद्ध कथाकार रूपेण कविना डॉक्टर बनमाली विश्वाल महोदयेन किमुक्तं तेन तस्य समीक्षासु
स्वर्गादपि गरीयसी में वर्णित कथाओं में भी व्यंग्य शैली में सामाजिक समस्याओं पर प्रकाश डाला गया है और कहीं कहीं समस्याओं का समाधान भी सुझाए गए हैं। इन कथाओं में कथ्य भाव शैली, भाषा, कथोपकथन एवं परिवेश आदि सभी दृष्टियों से हास्य व्यंग्य देखे जा सकते हैं। यहाँ एक दूसरा वैशिष्ट्य है, उनका कहना है कि उनके कथाओं में केवल कथाओं में सीमित नहीं है, विषयों में सीमित नहीं है, अपितु कहीं कहीं भी समाधान के रूप में कथा के माध्यम से समाधान भी किया गया है। ये था कवि डॉक्टर बनवाली विश्वाल का समीक्षा। एवं प्रकारेण ये स्वर्गपुरेति पुस्तकं तत्र प्रकाशकः विद्यते, स्वस्तिका प्रकाशकः राजपुरम कोलकाता इत्यतः एतत् पुस्तकं तत्र प्रकाशितं विद्यते। पुनः ग्रंथः भवति गर्त इति काव्यसंग्रह ग्रंथ। गर्त इति नामकरणेपि तत्र व्यंग्यं विद्यते। परिवर्तने अस्मिन् जगति सर्वं किंचित् परिवर्तितम् अस्ति रामगिर्जाश्रमः किंतु नास्ति सः समयः। रामगिर्जाश्रमः अस्ति परन्तु सः समयः नास्ति। अस्ति लिखनाय कालिदासस्य प्रकृष्ट इच्छा किंतु नास्ति तस्य उपादानम्, नास्ति तस्य धैर्यम्। तद्दिनस्य अधिक मनोज्ञा वल्कलेनापि रम्या शकुन्तला अद्य अकाल वार्धक्यग्रस्ता रुग्ना च दुष्यन्त स्व उदर पूरणाय परजनाश्रितः सर्वदमनः अधुना बालश्रमिकः अपेक्षमाणा तपस्विनी शकुन्तला आद्य प्रणयस्य उद्दीपन चिन्तया अनन्य मनसा किमपि न विचिन्तयति। न वा कोऽपि तपोधनः ऋषिः दुर्वासः आगच्छति, नापि अभिज्ञान स्वरूपं मुद्रिकां विलोक्य विस्मृत मिलनस्य पुनः उज्जीवन कामनया उस्मायितं दीर्घश्वासं त्यजति। तथापि महाकविः लिखन्यम् असिभरयति किंतु कथं लिखिष्यति, लिखितुम् उपादानं नास्ति, कथं लिखिष्यति इति एवं भावेन तत्र व्यंग्य रीत्या भाव गंभीरात्मक अर्थं प्रतिपाद्य वर्तमान स्थितेः गोपायितं रहस्यम् उपपाद्य व्यंग्य कविता संग्रहः गर्तः इति ग्रंथः विकसितः। चिन्तयन्तु सर्वे। अत्र संक्षेपेण मया अत्र तत् रहस्यम् अत्र उपपादनं विहितम् अस्ति। रामगिर्जाश्रमः किन्तु नास्ति स समयः। अस्ति लिखनाय कालिदासस्य प्रकृष्ट इच्छा किन्तु नास्ति तस्य उपादानं, नास्ति तु तस्य धैर्यम्। तद्दिनस्य अधिक मनोज्ञा वल्कलेनापि रम्या शकुन्तला अद्य अकाल वार्धक्यग्रस्ता रुग्ना च एवं भावेन अत्र व्यंग्य कथा माध्यमेन हास्य छलेन सह विषयः अत्र उपस्थापितः विद्यते। अधुनातन समाजस्य प्रकृतं रहस्यमत्र उद्घाटितं विद्यते। एवं प्रकारेण तत्र बहवः अनेकाः कथाः विद्यन्ते, यथा धूमकेतुः निद्रां जाहि सुते मम तव कृते पुरस्कारः। एवं प्रकारेण तत्र अस्मिन् काव्यग्रन्थे 54 कविताः समुपपादिताः अस्मिन् काव्यग्रन्थे। अत्र सर्वत्र कवेः चिन्तनं स्वतन्त्रं। धूमकेतुः इति अत्र अन्यत् एकं प्रतिपादनं कर्तुम् इच्छामि। धूमकेतुः इति प्रथम कवितायाम् अशुभ प्रतिपादिकस्य धूमकेतोः परिचयं प्रदाय तस्य स्वरूप प्रतिपादना अवसरे आधुनिक चरित्र विशेषस्य चारित्रिकं रहस्यम् उद्घाटितम्। यथोक्तं तत्र अनपेक्षितं मम जन्म न कस्यापि शुभसंख्येन मुखरितं नापि मंगलकामनया स्वागतीकृतम्। अहं धूमकेतुः अशुभस्य संकेतः
विप्लवस्य सूत्रधारः प्रलयस्य वार्तावहः मम पदभारः मयि निपतितः मम उदरं मम मांसेन पूरितम् आत्माधीना जिजीविषा विवर्धिता प्रतिस्पर्धा अहम धूमकेतुः अहम धूमकेतुः लुण्ठकानां पराङ्गपृष्ठानां कृते मम एष संगमः एतत् युद्धं देहि आह्वानं ग्रामपथयात्रा दिगन्तचुम्बी चित्कारः अहम धूमकेतुः जीवने धूमकेतुः प्रविष्टः इति कथने अमंगलम किंचित भविष्यति इति चिंता सर्वदा एव जायते। मम जीवने धूमकेतुः प्रविष्ट किंच किं वा करिष्यामि इति विचिन्त्य इति चिन्तापि जायते। धूमकेतु दर्शनेन अशुभस्य संकेतः विद्यते प्राप्यते इति एवं भावेन भावनायाः उद्रेकः जायते। अस्मिन् लौकिक जगति वयं जानीमः अत्र सर्वत्र तस्य निन्दनं भवति मुखभृकुञ्चनं तथापि स जीवति संग्रामं करोति युद्धं देहि इति आह्वानं साधयति तस्य संग्रामः लुण्ठनस्य विरुद्धे अतः स दलितानाम् आत्मीयः श्रमजीविनां मुखपात्रः अत्याचारेण प्रपीडिताः श्रमजीविनः दलिताः लुण्ठिताः दरिद्राः शोषिताश्च यदि कोऽपि एतस्य विरुद्धे संग्रामं करोति तर्हि सः धूमकेतु इव वर्जनीयः भवति। अत्याचारिणः तस्य उपरि अत्याचारं कुर्वन्ति तथापि तस्य संग्रामेन कदाचित् प्रलयोऽपि समागच्छति दलितानां मनसि काञ्चित् दशां सञ्चारयति जया आशया स्वकीयस्य दुःखं विस्मृत्य स्वजीवनम् अतिवाहयन्ति ते इति तात्पर्येण कविता इयं विकसिता भवति। यत्र कविः डॉक्टर नायक महोदयः अत्र अत्याचार शोषक लुण्ठकादीनां विरुद्धे संग्रामं साध्यमानानां धूमकेतु स्वरूपाणां सहायतां कर्तुं प्रेरयति। यत् मया उक्तं गर्त इति काव्यग्रन्थस्य यत् नामकरणस्य किं च तात्पर्यम् इति विषये मयापि तत्र काचित् समीक्षा विहिता। मन्मतानुसारेण अत्र कश्चित् विषयः अपि तत्र समुपस्थापितः। गर्तः इति ग्रन्थस्य अध्ययन अवसरे मनसि स्वतः एव प्रश्नः समागच्छति यत् 54 संख्यक कवितालयस्य अस्य ग्रन्थस्य नामकरणं कथं गर्तः इति विहितं काव्यकारेण। यतोहि 54 कवितासु गर्तः इत्यपि एका कविता अन्याः कविताः आधारीकृत्य अस्य नामकरणं भवितुम् अपरति इति जायमानायां विकित्सिकायाम् उच्यते गर्त इति नामकरणं तत्रस्थ गर्त इति कवितायाः रहस्य उपादानेन सार्थक्यं विद्यते। किं न नक्तं दीवम् अन्यस्य अपकार साधनाय महता यत्नेन कोऽपि गर्तान् विनिर्माय स्वस्य प्रसिद्धिं स्थापयति स्वस्य सर्वविधाम् उन्नतिं साधयति च सर्वथा एव अन्यस्य हानिं साधयति। किमर्थं न स्वस्वार्थ सिद्ध्यर्थं किन्तु एकस्मिन् दिने ते गर्ताः सर्वे मिलित्वा तेषाम् अन्तः तमेव गर्त निर्मातारं पातयित्वा सुखम् अनुभवन्ति इति गर्तः इति कवितायाः सामासिकः अर्थः मया अत्र प्रतिपादितः। यथोक्तं तत्र एकदा सायंकाले कविभाषायाम् एकदा सायंकाले तस्य क्रन्दनं श्रुत्वा मया पृष्टः केन पातितः अस्ति अति प्रयत्नेन दीवानक्तं मुसिकस्य इव अन्यस्य कृते मया उत्खन्निताः गर्ताः
आत्मार्थ पूरणे किंतु एकीभूताः निर्बोधास्ते तेषाम् अन्तः मामेव पातयित्वा आनन्दं लभन्ते। व्यंग्य रूपम आश्रितायाः अस्याः कवितायाः रहस्यगत अर्थस्तु भिन्न एव। वयं जानीमः अधुनातन समाजस्य व्यक्तिचरित्रं भ्रष्टं संजातं स्वस्य उन्नतिं प्रसिद्धिं च प्राप्तुम् अन्यस्य क्षतिसाधने तस्य न कश्चित् अनाग्रहः विद्यते येन स सर्वदा अपरस्य कृते गर्तं विनिर्माति अपरस्य क्षतिं साधयितुं हानिं साधयितुं क्षतिं साधयितुं विनाशं साधयितुं च परन्तु स न जानाति अन्त्ये स एव तस्मिन् गर्ते पतित्वा चित्कारं करिष्यति। तस्य उद्धारणाय न कोऽपि तत्र स्थास्यति ततो हि गर्ते ही एव स पतितः स्वकीयया कुबुद्ध्या एव स्वयं पतितः। बुद्धिस्तु तस्य शरीरे विद्यते परन्तु तस्य एतादृशीं स्थितिं ज्ञातुं न कोऽपि समर्थः भवति। अधुना मानव समाजस्य एतादृशी अवस्था सर्वत्र परिलक्ष्यते। स्वस्वार्थस्य पूरणाय परिपूरणाय किंचिदपि कर्म कर्तुं शक्नोति अयं समाजः। अधुनातन समाजे रिसेंटली वयं जानीमः पश्चिमबंग प्रदेशस्य संदेशखाली भवतु अथवा उत्तर प्रदेशस्य उन्नारिति स्थानं भवतु सर्वत्र एव जे खलु दुर्नीतिपरायणाः जनाः अन्यस्य क्षतिं साधयितुं गर्तं विनिर्मान्ति ते एकस्मिन् दिने अवश्यम् एव तस्मिन् गर्ते एव पतन्ति। तस्य एतादृशीं स्थितिं ज्ञातुं ते समर्थाः न भवन्ति यत् अहमपि एकस्मिन् दिने एतद् एव भविष्यामि इति। एतस्य परिसमाप्तिस्तु अतीव भयंकरा भविष्यति। अन्त्ये क्रन्दति यस्य स्वरस्य ध्वनिर्न विद्यते अन्त्ये आह्वयति आह्वानं न श्रूयते अंतरात्मा किंचित वक्तुम अभिलषति किंतु तत् प्रमत्त प्रलाप अपि न बोध्यते। एवं प्रकारेण अस्य ग्रन्थस्य सर्वासु एव कवितासु एतस्याः अवस्थायाः अवलोकनं विधीयते। अन्त्यस्य फलम् अपि गर्तः इव निर्णीयते इति धिया ग्रन्थस्य अस्य नामकरणं गर्तः इति प्रतिपादितं काव्यकारेण। तत्र सर्वत्र आदर्श समाज गठनाय प्रेरणा विहिता अन्यायस्य विरोधः प्रदर्शितः व्यक्ति चरित्रस्य निर्माणाय उपायः अपि प्रतिपादितः। इतः पूर्वम् एकस्मिन् विषये मम अपि विषय उपस्थापना आसीत्। तत्र वीरेन्द्र भट्टाचार्य कृतिषु गवेषणाधारा इति विषये तत्रापि शार्दूल शकटम् इति नाटकं तत्रापि आधुनिक नाटके किं विद्यते न श्रमिकानां दुरूह अवस्था विद्यते दुःखावस्था निर्मिता विद्यते तत्र वर्णना विद्यते। अत्र एवं प्रकारेण प्रमोद कुमार नायकस्य नायक महोदयानां गुरुवर्याणां सर्वत्र कथासु समाज सुस्थ समाजस्य गठनाय तत्र प्रेरणा अभिहिता विद्यते। मनसः गतिः काचित् अधीरा चञ्चला च अवशीभूतम् अस्माकम् इन्द्रियं मनः इति एकादश इन्द्रियं विद्यते। मम स्वस्य समाग्रही भावम् अधुना विनियन्त्रयितुं न शक्नोमि। तथ्यमिदं प्रमाणयितुं कवेः अन्यत् एकम् उदाहरणम् अत्र उपस्थापयितुं प्रेरयति मे मनः। यदि समयः विद्यते तत्र उपस्थापनं कर्तुम् अभिलषामि। अन्यायस्य विरुद्धे सुर उत्तोलनाय कवेः सर्वत्र एव तेषां ग्रन्थे एव निवेदनं विद्यते ग्रन्थे एव संकलनं विद्यते अन्यायस्य प्रतिरोधं कर्तुं। समाजे प्रतिष्ठितं वयं जानीमः वानरत्रयस्य चित्रं यत्र एकः अन्धः
अन्यः मूकः अपरस्तु जडः तेषु एकस्य मुखे अपरस्य चक्षुषि अन्यस्य कर्णे च हस्तद्वयं विद्यते अंधस्य दर्शनं नास्ति मूकस्य चित्कारः न विद्यते जडस्य श्रवणं नास्ति अतः एतेषां मनसि विद्रोहस्य प्रश्नोऽपि न विद्यते यदि अहं न पश्यामि यदि अहं न शृणोमि यदि अहं न जानामि कथं वा कुत्र वा कुतो वा विरोधः समायाति अतः विद्रोहस्य प्रश्नोऽपि न विद्यते न प्रकाशते मुखः हृदयस्य वार्तां न विद्यते विवेकस्य प्रेरणा जडस्य अन्धस्य च यतो हि एते समाजस्य कलुषितं चरित्रं न ज्ञातुं प्रतिज्ञाबद्धाः ते प्रतिज्ञाबद्धाः सन्ति अहं वा वयं समाजस्य कलुषितं चित्रं ज्ञातुं न समुत्सुकाः किन्तु यः वदति पश्यति शृणोति च सः अवश्यं स्वस्य प्रतिक्रियां ज्ञापयति विद्रोहं प्रदर्शयति संग्रामं चालयति च अतः नास्ति तस्य अभिनन्दनं नापि पूजनं न वा विमन्ननम् अलङ्करणं किन्तु सः द्रष्टुं पारयति च वक्तुं शक्नोति श्रोतुं पारयति च येन अत्याचारिणः समीपे विरोधं प्रकटयति दिगन्तचुम्बिनीं प्रतिक्रियां करोति अन्धृतस्य अन्यायस्य च वार्तां श्रवणे विक्षोभं प्रदर्शयति एतदेव महान् पुरस्कारः यत्र सर्वदा अन्यायस्य विरुद्धे संग्रामकरणाय कवेः उद्घोषणम् अत्याचारस्य निकटे विद्रोहकरणाय कवेः प्रेरणा अत्याचारस्य दमनीकरणाय कवेः प्रकृष्टचिन्तनं निहितं विद्यते निष्ठितं विद्यते मुखे कर्णे च हस्तं न उपस्थाप्य सर्वदा उत्तिष्ठत जाग्रत इति यत् कवेः उद्देश्यं भवति यत् सर्वथा अस्य कवेः देशात्मक बोधकतायाः गुणम् अपि प्रकटयति किंच अत्र विस्तरेण समयः सञ्जातः सर्वासु एव कवेः रचनासु कवेः भावः यद्यपि स्वतन्त्रः भिन्नश्च पर तथापि आशयस्तु एक एव दुर्नीतिः दूरीभूता भवतु अत्याचारस्य विनाशः भवतु अन्यायः बहिर्गच्छतु एवं भावेन कवेः चिन्तनम् आधुनिक संस्कृत साहित्य जगति सर्वथा उत्कृष्टं विद्यते इति विनिवेद्य पुनः पुनः तेभ्यः गुरुवर्येभ्यः अत्र श्रोतृभ्यः सर्वेभ्यः श्रोतृभ्यः विद्वद्भ्यः च मम प्रणमाञ्जलिं विनिवेद्य विरमामि। जयतु संस्कृतं जयतु भारतं जयतु व्यासश्री ज्ञानपीठ वक्तृतामाला जयतु संस्कृतं। धन्यवादाः। धन्यवादाः गिरिधारी पंडा महोदयाः। भवन्तः सुष्ठुरूपेण प्रमोद नायक कृत व्यंग्य काव्येषु गवेषणाधारा इति विषयम् आधारीकृत्य अत्र विषयान् उपस्थापितवन्तः। अस्माकं ये कवयः भवन्ति प्रमोद नायक महोदयाः ते समाजे प्रतिस्तरे निवसतां जनानां हृदयं पठितवन्तः। कीदृशाः जनाः किम् इच्छन्ति अर्थात् दरिद्राः किम् इच्छन्ति धनिनः किम् इच्छन्ति तत्सर्वं तेषां रचनासु ते प्रकटीकृतवन्तः। कदाचित् समाजं व्यङ्ग्यदृष्ट्या ते प्रतिपादितवन्तः। तेषां लक्ष्यं तु एतावत् आसीत् यथा ये इदानीं समाजं परिचालयन्ति ते यथा सतर्काः भविष्यन्ति कुमार्गे यथा प्रचलिताः न भविष्यन्ति दरिद्राः कथम् अत्याचारिताः भवन्ति कथं बुभुक्षिताः अन्न अभावेन प्राणत्यागं कुर्वन्ति तेषां कृते यदि शासकाः किमपि करिष्यन्ति तर्हि तेषामपि उन्नतिः भविष्यति। पुनश्च ये तावत् इदानीम् अन्यस्य क्षतिं वा अहितं साधयन्ति तद् अहितं तेषामपि भवितुम् अर्हति। अस्मिन् सन्दर्भे भवन्तः गर्त इति तेषां
रचनाम् अत्र भवन्तः उपस्थापितवन्तः। पुनश्च कथा सप्तति इतः तत्र बहुविध कथाः भवन्तः उपस्थापितवन्तः, याः कथाः अस्माकं सामाजिकानाम् अत्यन्त उपकारिण्यः भवन्ति। इति हेतु व्यासश्री परिवार पक्षतः भवतां बहुवारं स्वागतं कृतज्ञतां भवतां कृते विनिवेदयामि। पुनश्च अत्र ये सर्वे श्रोतारः अस्माभिः सह संयोजिताः सन्ति, पुनश्च भवन्तः यथा उक्तवन्तः तेषां काव्यधाराम् आधारीकृत्य वा तेषां रचनाम् आधारीकृत्य बहुत्र गवेषणा प्रचलति। यथा तिरुपति केन्द्रीय संस्कृत विश्वविद्यालये, पुनश्च कोलकाता विश्वविद्यालये, पुनश्च न केवलं पश्चिमबंगे उत्कल प्रदेशे वा तिरुपतौ बहुत्र भारतवर्षे तेषां रचनाम् आधारीकृत्य, कोटा विश्वविद्यालय राजस्थाने अपि तत्र गवेषणं भवति तेषां रचनाम् आधारीकृत्य। तर्हि अवश्यम् अत्र ये अस्माकं शोधछात्राः सन्ति, ये तावत् मार्गदर्शकाः सन्ति, तेषां कृते इयं प्रेरणा अवश्यमेव भविष्यति। प्रमोदनायक महोदयानां याः रचनाः सन्ति तत्र कथं गवेषणं कर्तुम् अस्माकं छात्राः प्रभवेयुः, अवश्यं ते छात्राणां कृते पथप्रदर्शनं करिष्यन्ति। अपि च छात्राः तेषां रचनां पठित्वा तत्र किं किं गवेषणं भवितुम् अर्हति अस्मिन् विषये अपि ते प्रवृत्ताः भविष्यन्ति। अस्तु, व्यासश्री परिवार पक्षतः भवतां कृते साधुवादं कृतज्ञतां विनिवेदयामि। अत्र अस्माभिः सह बहवः विद्वांसः संयोजिताः सन्ति। तत्र सुशान्त मंडल महोदयः, यथा भवन्तः उक्तवन्तः सुनंदा दे अपि अत्र संयोजिताः अस्ति। सुब्रत सरकार, शोभा मंडल, अस्माकम् अग्रजकल्पः सुशांत कुमार राज महोदयः, पूर्णचंद्र उपाध्याय महोदयः, अस्माकम् आचार्यः प्रमोद चंद्र मिश्र महोदयः, ये आद्यतः इदानीं यावत् अस्माभिः सह संयोजिताः सन्ति। महदिदं सौभाग्यं प्रमोद नायक महोदयः अपि अत्र विराजिताः सन्ति, अस्माभिः सह संयोजिताः सन्ति। यदि ते किंचित कथयिष्यन्ति अस्माकं कार्यक्रमः कथं प्रचलति वा तेषां वा स्वकीय काव्यस्य उपरि कथं गवेषणा भवति, यदि ते निमेषद्वयं कथयिष्यन्ति तर्हि अत्र ये अस्माकं शोधछात्राः सन्ति ते उद्बुद्धाः भविष्यन्ति। अस्तु, पुनश्च नारायण नम्बोदरी महोदयः केरलतः संयोजिताः सन्ति। कुलदीप कुमार महोदयः, गतिकृष्ण पाणिग्राही महोदयः, गगन चंद्र दे महोदयः, डॉक्टर प्रकाश चंद्र मिश्र महोदयः, सुनेली देवी महोदयः, चंदन महांती महोदयः, अस्माकं परिचिताः ललिता रानी महोदयः, अपि च बहवः शोधछात्राः बादल देव शर्माणः, अतनु आढ्य महोदयः, अस्माकं रायगंज संस्कृत विभागस्य विभागीय मुख्याः संयोजिताः सन्ति। अत्र उपस्थितेभ्यः सर्वेभ्यः व्यासश्री परिवार पक्षतः अहं साधुवादं कृतज्ञतां विनिवेदयामि। इदानीम् अहम् अनुरुन्धे अस्माकं प्रमोद नायक महोदयान्, यदि ते कृपया निमेषद्वयम् अस्माकं शोधछात्राणां कृते किमपि उपदेश्यन्ति वा किमपि तत्र उपस्थापनं करिष्यन्ति। आचार्यः प्रमोद नायक महोदयः। सर्वेभ्यो नमो नमः। वस्तुतः मम अद्य किमपि कथनं नास्ति। अहं मन्त्रमुग्धः। भवतां सर्वेषां कृते गुरुवराणां कृते मम प्रणामाः। श्रद्धेय प्रशांत कुमार, श्रद्धेय गिरिधारी प्रशांत कुमार महल महोदयाः, गिरिधारी पंडा महोदयाः सन्ति। अनुजाः बुद्धेश्वर षडङ्गिनः सन्ति। सर्वेषां कृते शुभाशीर्वादाः, शुभ कल्याण वाक्यानि। वस्तुतः गिरिधारी मुखात् यदेव श्रुतं मया, यदा अहं किमपि लिखितवान् तदानीं मम विषयेषु एवं विधाः विचाराः सन्ति अहं नैव जानामि स्म। केवलं लिखितवान्। भवतां प्रयत्नः एतादृशः भवति
भवन्तः एवं रूपेण अत्र आलोचयन्ति अहं वस्तुतः वाग् रहितः भवामि अन्यस्मिन् कदा आलोचनं करिष्यामि सर्वेषां कृते साधुवादाः प्रोफेसर गुरुवराणां हरिकृष्ण शतपथी महोदयानां कृते प्रोफेसर प्रमोद कुमार मिश्र महोदयानां कृते मम प्रणामाञ्जलयः सर्वेषां कृते नमो नमः धन्यवादाः। धन्यवादाः प्रमोद नायक महोदयः। मम साक्षात् यतोहि गुरवः सन्ति एते महोदयः। अस्माकं छात्राणाम् इदं महत् सौभाग्यं येषां विषये अद्य आलोचना भवति ते साक्षात् अत्र संयोजिताः सन्ति इति हेतु छात्राः अवश्यमेव उद्बुद्धाः भविष्यन्ति तेषां रचनायाः उपरि ते गवेषणम् अवश्यं करिष्यन्ति इति अहं मन्ये। अत्र अस्तु आगामिनि सुनन्दा दे इति अस्ति गवेषिका मन्ये। अहं सुनन्दा दे मधुरं मधुरम् इति आश्रित्य मम एम्फिल् भवती वीडियो उद्घाटयतु मुखं प्रदर्शयतु अत्र प्रमोद नायक महोदयः सन्ति। प्रणमामि। अस्तु महाभागाः इदानीं इयं सुनन्दा दे अस्माकं केन्द्रीय संस्कृत विश्वविद्यालये मत् अधीने एव गवेषिकारूपेण कार्यं करोति। अल्लाहाबाद नगरे इदानीं तु पोस्ट स्टडी निमित्तं सा गता आसीत्। प्रमोद नायक महोदयानाम् उपरि एम्फिल् थीसिस् तया लिखितम् उपाधि अपि प्राप्ता। बहु सुखं। धन्यवादः। सर्वेभ्यः धन्यवादं। पूर्णचन्द्र उपाध्याय महोदय अपि सन्ति ते कोटा विश्वविद्यालये अपि मार्गदर्शकाः आसन्। महोदयानां वतीने प्रमोद कुमार नायक काव्यकृतिषु सामाजिक मूल्यबोधः इति विषयस्य उपरि एतेषां मार्गदर्शनेन कार्यं समाप्तं जातं मन्ये। समाप्तं जातम्। इदानीं गौरी बसाक तिरुपति संस्कृत विश्वविद्यालये प्रमोद कुमार नायक कृतिषु आलंकारिक मूल्यबोध अथवा एवं किमपि विषय अलंकार ललित प्रोफेसर ललिताराणी महोदयेन मार्गदर्शनेन करोति। पूर्णचन्द्र महोदय यदि किञ्चित् वाक्यद्वयं वक्तुम् इच्छन्ति। समयस्तु सञ्जातः सर्वं किमपि उक्तमेव गिरिधर महोदयेन तत्र न किमपि शिष्टं वर्तते अलं पर्याप्तं वर्तते समीचीनं शोभनं धन्यवादः। अस्तु तर्हि आगामिनि भानुवासरे कः कार्यक्रमः भविष्यति यदि काचित् सूचना वर्तते तर्हि इदानीम् अहम् अनुरुन्धे अस्माकं समन्वयक महोदयान् ते अत्र उपस्थापयन्तु अन्यथा अग्रे गच्छामः। अस्माभिः तु पत्रं लिखितं किन्तु मया विस्मृतं यतोहि पार्वती महोदया केरलदेशीया सा तु ताः वदिष्यन्ति 10 मार्च मासस्य 2 तारिकायां प्रीतिपूजार महोदय गुजराततः वदिष्यन्ति मध्ये 28 तारिका अस्ति। पत्रम् अस्माभिः लिखितम् इदानीं यावत् स्पष्टं न जातं तथापि पश्यामः। अस्माकं सुशान्त राज महोदयाः मुखाः सन्ति तत्र सूर्यमहोदयानाम् उपरि अपि वक्तव्यम् अपेक्षते। सत्यं सत्यं तेषाम् उपरि यदि कश्चन कोऽपि इच्छति तर्हि दातुं प्रयच्छति अन्यथा पश्यामः। अस्तु कालः बहु जातः। गिरिधारी पण्डा महोदयानां कृते स्वतन्त्रतया धन्यवाद वाक्यं व्याहरामि। किमर्थमिति कृते वस्तुतः ते तु रोगग्रस्ताः सम्पूर्णरोगग्रस्ताः। मया तु अनुरोधः वारद्वयं कृतः। गतदिवसे अपि ते लिखन्ति यत् मम शरीरं समीचीनं नास्ति कंठे स्पष्टता नास्ति कथं वैखरी समागमिष्यति। मया तु उक्तं विदुषां सरस्वती सेवा यत्र भवति तदा रोगः अपि दूरं पलायते। यस्तुतः किं भवति न कारयति प्रतिभा तथा प्रमोद नायक महोदय उक्तं कारयति प्रतिभा यत्र अस्ति सा प्रतिभा तु तथा विस्तृता न भवति किन्तु भावयत्री प्रतिभा तामेव विकासयति। एतदर्थम् अपूर्वं यद् वस्तु लोचनकारः तत्र वदति कारयति प्रतिभां विस्तृतीकरणाय भावयत्री प्रतिभाया आवश्यकता वर्तते। अस्तु बहु शोभनं किन्तु गिरिधारी पण्डा महोदयेन स्वकीय अनुभूतिपूर्वकमेव उपस्थापितम्।
गिरिधारी पंडा महोदय वस्तुतः सहृदय। सहृदय भवतां मुखे सदा सर्वदा अमृतं वर्षतु, भवतां वाक्यमपि अमृतमयं भवतु, येन गिरिधारी पंडा महोदयानाम् उत्तरोत्तरोन्नतिर्भवतु। अस्तु तर्हि शान्तिपाठं करिष्यामः। सः न केवलं वैयाकरणः तस्य काव्यानुशीलनाभ्यासवशात् विशदीकृते मनोमुकुरे तन्मयी स्वहृदय संवाद सहृदय सुहृदय संवाद भाज सहृदय अयमेव सहृदय न केवलं वैयाकरण इति। अच्छा तर्हि इदानीं पंडा महोदयाः यदि सन्ति तर्हि शान्तिमन्त्रम् उपस्थापयन्तु। उमाकान्त पंडा महोदयः नास्ति कृष्ण अस्ति। हरि ओम। हाँ प्रारभ्यताम्। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम द्यौः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि। ओम शान्ति शान्ति शान्ति। नमो नमः। गुरु कृपा ही केवलम इति न्यायेन अत्र संपादितम्। नमो नमः। साक्षात तम गुरु थिले आ कोन काली पर्यंत भाबिथिली कहि परिबेनी। आज सकाळे भी मु जोर रे काश होतला। आगे हां प्रमोद भाईना को नमस्कार। प्रमोद भाईना हमको भूली जाउछन पाए ना ना हो ये शांति मंत्र उपस्थापन। सर्वे भवन्तु सुखिनः सर्वे निरामयः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। जयतु भारतम जयतु संस्कृतम जयतु अनुसंधानम जयतु विश्वायनम जयतु व्यासायनम। अस्तु सर्वेभ्यः नमो नमः। विश्वायनं भविष्यति। अस्तु।